तस्मात् तस्य निरूपणं कर्तव्यं। निरूपणं च लक्षणप्रमाणाभ्यां वस्तुसिद्धिः इत्युच्यते। तथा च लक्षणं प्रमाणम् एतद् द्वयं प्रदर्श्य अनन्तरं प्रमाणान्तरविरोधं परिहृत्य एवं रूपेण अस्माभिः वस्तुतत्त्वं प्रतिपादनीयम् अस्ति। एवं रूपेण यत् वस्तुतत्त्वं निरूप्यते तदेव प्रतिपादनम् अथवा मीमांसा इत्युच्यते इति वयं वक्तुं शक्नुमः। तथा च यथा बहवः चिन्तयन्ति अस्माकं ग्रन्थाः कथं वर्तन्ते इत्युक्ते जनाः न पश्यन्ति न जानन्ति। तस्मात् जनाः किं चिन्तयन्ति तत्र किमपि महत्त्वपूर्णः विषयः लिखितो वर्तते तत्र एवं भवति इति उच्यते इति। तथा न, केवलम् एवं भवति इति उच्यते इति न, एवमेव भवति इति तत्र निरूप्यते अयं विषयः। प्रतिपादनपूर्वकं तस्य एक्स्पेरिमेंट द्वारा, एक्स्पेरिमेंट इत्युक्ते अन्वयव्यतिरेकाभ्यां परीक्षा कर्तव्या, अन्वयव्यतिरेकाभ्यां परीक्षा कर्तव्या।